ओम नमो भगवते वासुदेवाथ एकविंशोऽध्यायः श्रीभगवानुवाच एतान्मत्पदो हेत्वा भक्तिज्ञानक्रियात्मवान् क्षुद्रान् कामाश्चले प्राणे जुषन्तः संसरन्ति ते स्वेष्वेऽधिकारयानिष्टः सा गुणः परिकीर्तितः विपर्यस्तु दोषस्यादभयोरेशनिश्चयः सद्यसद्य विधीयेत समानेष्वपि वस्तुषु द्रव्यस्य विचिकित्सार्थः गुणदोषो स्वभावो धर्मार्थे व्यवहारार्थं यात्रार्थमिति चागनचानक दर्शितोऽयं मायाचारो धर्ममद्वैताद्रं भूम्यं यज्ञनिलाकाशा भूतानां पञ्चधातवः ब्रह्मस्थावरादीनां शारीरा आत्मसंयुता वेदेन नामरूपाणि विषमाणि समेष्वभिधातुशुद्धविकल्प्यन्ते एतेषां स्वार्थसिद्धये देशकालादिभावानां वस्तूनां मम सत्तम गुणदोषो विधीयेत नियमार्थं हि कर्मणाम् अकृष्णसारोदेशानाम् अब्रह्मण्यसुचिर्भवेत् कृष्णसारोऽप्यसौवीरकीकटा संस्कृतेर्णं कर्मण्यगुणवान् कालो द्रव्यतः स्वत एव वा यतो निवर्तते कर्म सदोषो कर्मकस्मृतः द्रव्यस्य सद्यसद्ये च द्रव्येण वचनेन च संस्कारेणाथ कालेन महत्त्वाल्पतयावधायाथवा शक्त्याशक्त्याथवा बुद्ध्या समृद्ध्या च यथात्मने अघं कुर्वन्ति यथा देशावस्थानुसारतः यान्यादर्वसदन्तूनां रसतेजसचर्मणां कालवायुग्निमृत्यो ये पार्थिवानां यथा युधे अमेध्यलप्तं यतेन यदीयेन गन्धं लेपं व्यपयति भजते प्रकृतिं तस्य तच्छोचं चाण्डावदिष्यते स्नानदानतपोवस्था वीर्यसंस्कारकर्मजे मत्स्मृत्या चात्मनः शौचं शुद्धः कर्माचरेद्विजा मंत्रस्य च परिज्ञानं कर्मशुद्धेर्मदर्पणं धर्मसम्पद्यते षड्भिरधर्मस्तु विपर्यः क्वचिद्गुणोऽपि दोषस्य दोषोऽपि विधिना गुणः क्व गुणदोषार्थनियमस्तद्भिधामेव बाधते समानकर्माचरणं प्रतिदानं न पादकम् औत्पत्तिको गुणसङ्गो नश्या न पतत्यतः यतो यतो निवर्तेत विमुच्येत ततस्ततः एष धर्मोऽर्णां क्षेमः शोकमोहभयापः विशेषगुणाध्यासात् पुंसः सत्सङ्गस्ततो भवेत् सङ्गास्तत्र भवेत् कामः कामादेव कलिन्नणां कले दुर्विषः क्रोधस्तमस्तमनुवर्तते तमसा कृष्यते पुंसश्चेतनाभ्युपनिर्तं तया बृहदः जातः जन्तुः शून्याय कल्पते ततोऽस्य स्वार्थविभ्रंशो मूर्छितस्य मृतस्य वश्याभिनिवेशेनं तानात्मानं वेदनापरं वृक्षजीविकया जीवन् व्यर्थं यश्रेव यस्वसन् फलश्रुतिरियं नृणां न श्रेयोरोचनं परं श्रेयो विवेक्षया प्रोक्तं यथा वेषज्यरोचनम् अपत्यैव हि कामेषु प्राणेषु स्वजनेषु च आसक्तमनसो परिमर्त्य आत्मनोऽन्यर्थहेतुषु न तान् स्वार्थं भ्राम्यतो विजनाध्वनि कथं यञ्जात पुनस्तेषु तास्तमोपशतो बुधः एवं व्यवसतं केचिदवज्ञाय कुबद्धया फलश्रुतिं कुसमतां न वेदज्ञा वदन्ति हि कामना कृपणा लब्धा पुष्पेषु फलवर्धया अग्निमूर्ध्ना धूमतान्ता स्वं लोकं न विदन्ति ते न ते मामङ्गजानन्ति हृदस्थं इदं यथा उक्तशस्त्राय श्रुतपो यथा निहारचक्षुषा ते मे मतमतिज्ञाय परोक्षं विषयात्मका हिंसायां यदि रागस्यात् यज्ञ एव न चोदना हिंसा विहारय लब्धे पशुचे स्वसुखेच्छया यन्ते देवता यज्ञे पितृभूतपतिङ्गलाः स्वप्नोपमं लोकमसन्तं श्रवणप्रियम् आशसो यदि सङ्कल्प्य त्यजन्यर्थान् यथापणे रजसत्त्वतमो निष्ठा रजसत्त्वतमोजसा उपासतेन्द्रमुख्यान् देवादीन् न तथैव माम् इष्टिह देवता यज्ञर्गत्वा रंस्यामहे दिवे तस्यान्तैः भूयास्म महाशाला महाकुलाः एवं पुष्पतया वाचा व्यक्षिप्तः मनसां नृणां मानिनां चातिस्तब्धानां मध्वार्तापि न रोचते वेदा ब्रह्मात्मविषयस्निकाण्डविषया इमे परोक्षवाद ऋषिः परोक्षं मम च प्रियम् शब्द ब्रह्म सदुर्बोधं प्राणेन्द्रियमनोमयम् अनन्तपारं गम्भीरं दुर्विगाह्यं समुद्रवत् मयोपपृङ्गतं भूम्ना ब्रह्मणानन्तशक्तिना भूतेषु गुरुस्वरूपेण विशेषूर्णैव लक्ष्यते यथोर्णनाभिहृदया दुर्णामद्वमते मुखात् आकाशात् घोषभान् प्राणो मनसा स्पर्शरूपिणा छन्दोमयो मृतमया सहस्रपदवीं प्रभो ओङ्काराद्व्यञ्जतस्पर्शस्वरोऽस्मान्तस्त्वभूषितां विचित्रभाषाविदतां छन्दोभिश्चतुरोत्तरै अन्तपारां बृहतिं सृजत्याक्षपते स्वयं गायतृष्णकनष्टप्छन्न अनष्टप् च बृहति पङ्क्तिरेव तृष्टव जगत् यदच्छन्दो यत्यष्टति जगद्विराट् किं वदत्ते किमाचष्टे किमनोर्ध्य विकल्पये यत्यस्यार्धयं लोके नान्यो मद्वेद कश्चन मां वदत्ति वदत्ते मां विकल्पायवयं विकल्प्यापह्यते त्वयम् एतावान् सर्ववेदार्थः शब्द आस्थाय मां विदां मायामात्रमनुद्यान्ते प्रतिशद्य प्रसीदति यजश्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे एकविंशोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय द्वाविंशोऽध्यायः श्रीर्धुवाच कति तत्त्वानि विश्वेश संख्यातान्यस्य संख्यातान् ऋषिभिः प्रभो
नवैकादश पञ्चात्रीण्याथ त्वमिह स्वश्रमा केचित् षड्विंशतिप्राहोरपरपञ्चविंशतिं सप्तैके नव षड्केचित् चत्वारेकादशापरे केचित् सप्तदश प्राहो षोडशैके त्रयोदश एतावत्त्वमि सङ्ख्यानां ऋषयो यद्विवक्ष्या गायन्ति पृथुगायस्मन्निदं नो वक्तुमर्हसि। श्रीभगवानुवाच युक्तं च सन्ति सर्वत्र भाषन्ते ब्राह्मणा यथा मायां मदीयमनुगृह्य वदतां किं न दुर्घटं नैतदेवं यथार्थं त्वं तयदहं निवच्मे तत्तथा एवं विवदां हेतुं शक्तियो मे दरत्याः यास्यां कदादासीद् विकल्पो वदतां पदं प्राप्ते शमदमेप्येति बाधस्तव मनुषाम्यति परस्परानुप्रवेशात् तत्त्वानां पुरुषसभा पौर्वापर्यप्रसङ्ख्यानं यथा भक्तर्विवक्षतम् एकस्मिन्नपि दृश्यन्ते प्रविष्टानीतराणि च पूर्वस्मिन् वा परस्मिन् वा तत्त्वे तत्त्वानि सर्वशः पौर्वापर्यमतोमेषां प्रसङ्ख्यानमभीप्सतां यथा विभक्तं यद्गात्रं यद्वक्त्रं गृह्णीमो युक्तिसम्भवात् अनाद्यवद्ययुक्तस्य पुरुषस्यात्मवेदनं स्वतो न सम्भवादन्यस्तत्त्वज्ञो ज्ञानदो भवेत् पुरुषेश्वरयोरत्र न वैलक्षण्यमन्यपि तदन्यकल्पनापार्थ ज्ञानं च प्रकृतिर्गुणः प्रकृतिर्गुणसाम्यं वै प्रकृतेनात्मनो गुणः सत्त्वं रजस्तमेति सत्युत्पत्त्यन्तहेतवः सत्त्वं ज्ञानं रजकर्म तमो ज्ञानमिहोच्यते गुणव्यतिकरः कालः स्वभावः सूत्रमेव च पुरुषः प्रकृतिर्व्यक्तम् अहङ्कारो नभो निलः ज्योतिरापक्षतिरिति तत्त्वान्युक्तानि मेनव श्रोत्रं त्वग्दर्शनं घ्राणो जिह्वेति ज्ञानशक्तिः वाक्पाण्यपस्तपायङ्घ्रि कर्माण्यङ्गोभयं मनः शब्दस्पर्शरसो गन्धो रूपं चैत्यर्थता जयः गत्यक्तोत्सर्गशिल्पानि कर्मायतनसिद्ध्यः सर्गादो प्रकृतिरीश्य कार्यकारणरूपिणी सत्त्वादिभिर्गुणे दत्ते पुरुषो व्यक्तैक्षते व्यक्तादयो विकुर्वाणा धातवः पुरुषेक्षया लब्ध्वा वीर्या सृजत्यन्यं संहिता प्रकृतिर्बलात् सप्तैव धातव इति तत्रार्थः पञ्चखादयः ज्ञानमात्मभयाधारस्ततो देहेन्द्रियासवः षडित्यत्रापि भूतानि पञ्चषष्ठपरपमान्तैर्युक्तात्मसम्भूते षष्ठ्युधं समुपाविशत् चत्वारि एवेति तत्रापि तेज आपोन्नमात्मनः जातानि तैरिदं जाता जन्माय वै न खलु सङ्ख्यानि सप्तदशके भूतमात्रेन्द्रियाणि च पञ्चपञ्चैकमनसा आत्मा सप्तदश स्मृतः तद्वत् षोडशसंस्थाने आत्मैव मन उच्यते भूतेन्द्रियाणि पञ्चैव मन आत्मा त्रयोदश एकादशत्वात्मासु महाभूतेन्द्रियाणि च अष्टो प्रकृतियश्चैव पुरुषश्च न वेत्यतः यदि नानाप्रसङ्ख्यानं तत्त्वानां ऋषिवीकृतं सर्वं न्यायं युक्तमत्वात् विदुषां किमशोभनम् उद्धवाच प्रकृतिपुरुषश्चोभो यद्यप्यात्मविलक्षणो अन्योन्यापाश्रयात् कृष्ण दृश्यते न विधातयोः प्रकृतौ लक्ष्यतो यात्मा प्रकृतिश्च यथात्मनि एवं मे पुण्डरीकाक्ष महान्तं संशयं हृदि चेत्तुमर्हसि सर्वज्ञ वचोभिर्नयनैर्पणे तत्त्वज्ञानं हि दीवानां प्रमोशस्तेऽत्र शक्तिदा त्वमेव यात्मा मायाता गतिं वेत्थ न चापर श्रीभगवानुवाच प्रकृतिपुरुषश्चेति विकल्पपुरुषस्व एष वैकारकः सर्गो गुणव्यतिकरात्मकः ममाङ्गमाया गुणवैयनेकदा विकल्पबुद्धिश्च गुणैर्विधत्ते वैकारकस्त्रिविधोऽध्यात्मनेकम् अथाधिदैवम् अधिभूतमन्यदृग्रूपमार्गं वपुरत्र रन्धे परस्परं सद्यति अस्वतके आत्मा यदेषाम् अपरो याद्य स्वयानुभूत्या किल सिद्धिसिद्धि एवं त्वगादि श्रवणादिचक्षुर्जिह्वादिनासादि च चित्तयुक्तं योऽसो गुणक्षोभकृतो विकारः प्रधानमूलान् महतः प्रसूतः अहं त्रिभिन्मोहविकल्पहेतुर्वैकारिकस्तामसेन्द्रियश्च आत्मा परिज्ञानमयो विवादो यस्तीति नास्ति इति विदार्थनिष्ठ व्यर्थो विनैवो परमेतवंसा मत्तः परावृत्य धियां स्वलोकात् उद्धवाच त्वत्तः परावृत्य धिया स्वकृते कर्मपि प्रभो उच्चावचान् यथा गेहान् गृह्णन्ते विसृजन्ति च तन्ममाख्या हि गोविन्द दुर्विभाव्यमनात्मविनैवेतत्प्रायशो लोके विद्वांसः सन्ति वञ्चिताः श्रीभगवानुवाच मनः कर्मयं नृणाम् इन्द्रिये पञ्चभिर्युतं लोकाल्लोकं प्रजात्यन्य आत्मा तदनुवर्तते ध्यायन्मनोन् विषयान् दृष्ट्वान् भानुश्रुतानघ उद्यत्सीदत्कर्मतन्त्रं स्मृतिस्तदनुसाम्यति विषयाभिनिवेशेन नात्मानं यत्स्मरेत् पुनः जन्तोर्वेगस्य जद्धोतिर्मृत्युरत्यन्तविस्मृतिः जन्मत्वात्मतया पुंसः सर्वभावेन भूरितः विषयं स्वीकृतिं प्राहुर्यथा स्वप्नं मनोरथं चेत्तं प्राक्तनं न स्मरत्यसौ तत्र पूर्वमात्मानम् अपूर्वं नानुपश्यति इन्द्रियाय न दृष्ट्वेदं त्रैवेद्यं भाति वस्तूनि बहिरन्तर्विधा हेतुर्जन्तो सज्जनकृत यथा नित्यदायङ्गभूतानि भवन्ति न भवन्ति च कालेन लक्ष्यवेगेन सूक्ष्मत्वान्य दृश्यते यथार्चसां स्रोतसां च फलानां वा वनस्पते तथैव सर्वभूतानां वयोवस्थादयः कृता सोऽयं दीपोर्चसां यद्वस्रोतसां तदिदं जलं सोऽयं पुमान् नितॄणां मृषा कीर्धे मृषायुषं मा स्वस्वकर्मबीजेन जायते सोऽप्यं पुमान् मृते वामरो भ्रान्त्या यदाग्निर्दारुसंयुतः निषेकर्वजन्मानि बाल्यकौमारयौवनं वयोमध्यं जरामृत्युरत्यवस्थास्तनोर्नव एतामनोरथा मयैर्यन्यस्योच्चावचस्तनुः गुणसङ्गादपादत्ते क्वचित् क्वचिज्जहाति च
आत्मनः पित्रे पुत्राभ्यां मनो ये मनुमेयो भवाप्यो न भवाप्य भवस्तो नामभिज्ञोद्वैलक्षणः तयोर्बीजविपाकाभ्यं यो विद्वाश्चन्म संयमो तयोर्विलक्षणो दृष्ट्वा एवं दृष्ट्वा तनो पृथक् प्रकृतेरेवमात्मानम् अविवेच्यावधापमान् तत्त्वेन स्पर्शसम्मूढ संसारं प्रतिपद्यते सत्त्वसङ्गादृशीन् देवान् रजसासुरमानुषान् तमसा भूतत्रियक्त्वं भ्रामितो यति कर्मभिः नृत्यतो गायतः पश्यन् यथैवानुकरोति तान् एवं बुद्धिर्गुणान् पश्यन् हि पश्यन् नीहोऽप्यनुकार्यते यथामसा प्रचलता तरवोऽपि चला एव चक्षुषा भ्राम्यमाणेन दृश्यते भ्रमति बुभु यथा मनोरथदियो विषयानुभवो मृषा स्वप्नदृष्टा सदाचारः तथा संसार आत्मनः अर्थे यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानश्च स्वप्नेनर्थागमो यथा तस्मादुद्धवमाभं च विषयान सदिन्द्रियै आत्मा ग्रहणनिर्वातं पश्य वैकल्पिकं भ्रमं क्षिप्तोपमानितो सद्भिः प्रलब्धो सोयितोऽथवा ताडितः सन्निबद्धो वा वृत्त्या वा परिहापितः निश्चितो मूत्रितो भाग्यैर्बहुधैवं प्रकम्पितः श्रेयस्काम कृच्छ्रगत आत्मनात्मानमुद्धवेत् श्रीयुद्धोवाच यथैव मनबुद्धेयं बदनो बदतांबर स्वदुस्सह मिमं मन्ये आत्मन्यसति क्रमात् विदुषामपि विश्वात्मन् प्रकृतिर्हि बलीयसे रते तद्धर्मनिरतान् शान्तास्ते चरणालयान् जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे द्वाविंशोऽध्यायः श्री राधा कृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। त्रयोविंशोऽध्यायः श्री बादरायण उवाच स एव मासं सतोद्भवेन भागवतमुख्येन दाशारमुख्य सभाजयन् मृत्युवचोपमुकुन्दस्तमावभासे श्रवणीय वीर्य श्री भगवानुवाच भार्यस्पत्य सवेनात्र साधुर्वेदर्जनैरिते द्रक्तेर्भिन्नो आत्मानं यसमाधातुमीश्वरः न तथा तप्यते विद्यपमान् बाणे सुमर्मगै यदा तदन्ति मर्मस्था यशदां पुरुषे सवा कथयन्ति महत्पुण्यम् इतिहासमयोद्भव तमहं वर्णयिष्यामि निबोधः सुसमाहितः केनचित् विक्षुणा गीतं परिभेदेन दुर्जनैः स्मृतादिति युक्तेन विपाकं निजकर्मणाम् अवन्तिषो द्विजकस्य दासीदाढ्यतमश्रिया वार्तावृत्तिकदर्यस्तु कामी लब्धोति कोपनः ज्ञातयोतितयस्तस्य वाङ्मात्रेणापि नृचतः शून्यावसद आत्मापि काले कामेरनर्चितः दुःशीलस्य कदर्यस्य द्रुह्यन्ते पुत्रबान्धवा दारादुहितरो भृत्य वशन्ननाचरन् प्रियं तस्यैवं यक्ष भृत्यस्य च तस्योभयलोकदा धर्मकामहीनस्य चक्रुधु पञ्चभागिनः तदावध्यानविस्वस्तपुण्यस्कन्दस्य भूरिद अर्थोऽप्यगच्छ निधनं वह्ययास परिश्रम ज्ञातयो जगृहो किंचित् किंचित् दर्शबोद्धवा देवता कारतः किंचित् ब्रह्मबन्धो न पार्थिवात् स एवं द्रविणे नष्ट धर्म कामविवर्जितः अपेक्षितश्च स्वजने चन्तमापादरत्यां तस्यैवं ध्यायतो दीर्घं नष्टरायस्तपस्विना कद्यतो बाष्पकण्ठश्च निर्वेदः सुमहानुभूत् स चाहेदमहो कष्टं वृथात्मानेनोतापितः न धर्माय न कामाय यस्यार्थायास ईदृशः प्रायेणार्थः कदर्याणां न सुखाय कदाचन इह चात्मोपदामाय मृतश्च नरकाय च यशो यस्य स्वनाम सद्दं श्लाघ्याये गुणनां गुणः लोभस्वल्पोपितान् हन्ति शूद्रो रूपमिवेप्सदम् अर्थस्य साधने सद्ये उत्कर्षे रक्षणे बे नाशोपभोग आयासस्त्रासश्चिन्ता प्रमोदनां स्थेयं हिंसा नतं दम्भ कामः क्रोधस्मयो मदः भेदो वैरम विश्वासः संस्पर्धा व्यसनानि च एते पञ्चदशानर्था यर्थमूलामतानृणां तस्मादनर्थमर्थाख्यं श्रेयोर्थे दूरतस्त्यजेत् पद्यन्ते भ्रातरोदारा पितरः स्मृतस्तदा एकस्निग्धः काकणिना सद्य सर्वैरयकृताः अर्थेनाल्प्यशायुते संरब्धा दीप्तमन्नवा त्यजन्त्यासु स्मृतोद्गन्ति सहसोत्मृत्य सौरदम् लब्ध्वा जन्मामरप्रार्थं मानुष्यं तद्विजाकृतां तदनादृत्य ये स्वार्थं ग्रन्थि यान्ति शुभां गतिं स्वर्गापवर्गयोर्द्वारं प्राप्य लोकमिमं पुमान् द्रविणे को न सज्जेत मर्त्यो नर्तश्धामनि देवर्षि पितृभूतानि ज्ञातीन् बन्धुष्भागिनः असंविभज्य चात्मानं यक्षवित्तपदत्यधः व्यर्थार्थे याज्वित्तं प्रमत्यस्य बलोबलं कुशलायेन सद्यन्ते जरठः किं न साधये कस्मात् संक्लिश्यते विद्वान् व्यर्थयार्थे यासकृत् कस्य जन्मायानूनं लोकोऽयं सुविमोहिता किं धनैर्धनदेवावय किं कामैर्वा कामदैर्हृदा मृत्युनाकृष्यमानस्य कर्मभिर्भूत जन्मदे नूनं मे भगवास्तुश्च सर्वदेवमयो हरि येन नीतो दशामेतं निर्वेदश्चात्मनप्लवः सोऽहं कालावशेषेण शोषयिष्येङ्गमात्मनः अप्रमत्तो खलस्वार्थे यदिष्यासिद्धात्मनि तत्र मामनुमोदेरन् देवस्त्रीभुवनेश्वरा मुहूर्तेन ब्रह्मलोकं खट्वाङ्गसमसाधयत् श्रीभगवानुवाच इत्यभिप्रेति मनसा युवन्त्योद्विजसत्तमा अनुमच्चरदयग्रन्थेन शान्तो भिक्षरवुन्मुनिः सचचार महिमेतां संयतात्मेन्द्रियाणि लः भिक्षार्थं नगरग्रामान् असङ्गोललक्षतो वशान् तम्बे
प्रवेशं भिक्षम् अवधूतमसज्जना दृष्ट्वा परिभवन् भद्रावह्निः विपरिभूतिभिः केचेत्रिवेणं जगुः रेगे पात्रं कमण्डलं पीठं चैकेक्षसूत्रं च कन्थां चीराणि केचन प्रदाय च मनस्थानि दर्शधान्यतुर्मने अन्नं च वेक्षसम्पन्नं भञ्जानश्च श्रुत्तटे मूत्रयन्ति च पापिष्ठास्तेवन् दश्य च मूर्तवी यतवाचं वाचयन्ति ताडयन्ति न भक्ति चेत् तर्जयन्त परे वाग्भिस्तेनो यमतिपादिनः वदनन्ति रज्ज्वातं केचित् बध्यतामिति शपन्ते कैव जानन्त एष धर्मध्वज षडाक्षीणवत्त इमां मृत्युमग्रहे स्वजनोज्जितः अहो एष महासारो दधिमान् किराडिव मौनेन साधयत्वर्थं भगवद्दृढनिश्चयः यत्येके सन्त्येनम् एके दुर्वादयन्ति च तं बबन्धो निरुधुर्यथा क्रीडनकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च यद्भोक्तव्यमात्मनोदिष्टं प्राप्तमबुध्यत परिभूत इमां गाथामगायत नराधमे पातयद्भि स्वधर्मस्थो धृतिमास्थाय सात्विकीं श्रीद्विजोवाच नायं जनो मे सुखदुःखहेतुर्न दैवतात्मा गृहकर्मकाला मनः परं कारणमामनन्ति संसारचक्रं परिवर्तयेद्य मनोगुणान् वे सृजते बलीयस्ततश्च कर्माणि विलक्षणानि शुक्लानि कृष्णानि तलोहितानि तेभ्यः सवर्णा श्रुतयो भवन्ति अनीह आत्मा मनसा समीहिता हिरण्मयो मत्सकोद्विचिष्टे मनस्वलिङ्गं परिगृह्य कामान् जशन्निबद्धो गुणसङ्गतो सौदानं स्वधर्मो नियमो यमश्च श्रुतं च कर्माणि च सद्व्रतानि सर्वे मनोनिग्रहलक्षणान्तः परो हि योगो मनसः समाधि समाहितं यस्य मनः प्रशान्तं दानादिवेक्यं वदतश्च कृत्यम् असंयतं यस्य मनोवदस्य दानादिविश्चेद परं गमेभिः मनोपश्यन्त्य एवं स्मदेवा मनश्च नान्यस्य वशं तमेति भीष्मो हि देव सहसा सहीयान् युञ्जाद्वशेतं सहि देवदेवः तं दुर्जयं शत्रुमसह्यवेगमरुन्तु तं तन्न भजत्य केचित् कुर्वन्ति सद्विघ्नः मत्रमर्त्य मित्राण्यदासीन रिपून् विमूढा देहं मनोमात्रमिमं गृहीत्वा ममाहमत्यन्दधियोपश्य एषोऽहमन्योयमिति भ्रमेण दुरन्तपारे तमसि भ्रमन्ति जनस्तु हेतु सुखदुःखयोश्चेत्कमात्मनश्चात्र हि भौमयोस्तत् जिह्वां क्वचित् सन्दशति स्वदद्भिः स्वद्वेदनायां कथमाय कुप्येत् दुःख्यस्य हेतुर्देवतास्तु क्यमात्मनस्तत्र विकारयोस्तद्यदङ्गमङ्गेन निहन्यते क्वचित् क्रुध्येत कस्मै पुरुषस्वदेहे आत्मा यदि स्यात् सुखदुःखहेतु किमन्यतस्तत्र निजस्वभावनयात्मनोऽन्यत् यत् तन्मृषाश्चात् क्रुध्येत कस्मान्न सुखं न दुःखं ग्रहानिमित्तं सुखदुःखयोश्चेत्कमात्मनोजस्य जनस्य देवे ग्रहर्गहिष्येव वदन्ति पीडां क्रुध्येत कस्मै पुरुषस्त्वदन्वः कर्मास्तु हेतु सुखदुःखयोश्चेत्कमात्मनस्तद्विजडाजडत्वे देहस्तु चित्पुरुषोऽयं सुवर्णः क्रुध्येत कस्मै नहि कर्ममूलं कालस्तु हेतु सुखदुःखयोश्चेत्कमात्मनस्तत्र तदात्मको सो नाग्निः तापो न हिमश्च तत्स्यात् क्रुध्येत कस्मै न परस्य द्वन्द्वं न केनचित् क्वापि कथञ्चनास्य द्वन्द्वपरागः परतः परस्य यथा मा संस्कृतिरूपेण स्यात् एवं प्रबुद्धो न भवेति भूतैः एतां स आस्थाय परात्मनिष्ठा मध्या सदां पूर्वतमैर्महर्षिभिः अहं तरिष्यामि चिरन्तपारं तमोमुकन्द्यां गृणिषेवयैव श्रीभगवानुवाच निर्वद्य नष्टद्रविणो गणतक्लमा बभ्रज्य गां पर्यटमान् इत्थं निराकृतो सद्भिरपि स्वधर्मादकं विदोमं मुनिराह गाथां सुखदुःखप्रदो नान्य पुरुषस्यात्मविभ्रमा मित्रोदासीन रिपवः संसारस्तमसकृतः तस्मात् सर्वात्मना तात निगृहाणमनोधिया मय्यावेशतया युक्ता आता एतावान् योगसंग्रह य एतां वीक्षणागीतां ब्रह्मनिष्ठां समाहिता धारय श्राव्य शृण्वन् द्वन्द्वैर्नेवा विभूयते श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धत्रयोविंशोऽध्यायः श्रीराधा कृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय। अवतारो हरेरियोऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ चतुर्विंशोऽध्यायः श्रीभगवानुवाच तते सम्प्रवक्ष्यामि सांख्यं पूर्वे विनश्यतं यद्विज्ञाय पमांसद्यो जैहाद्वैकल्पिकं भ्रमम् आसज्ञानमथोऽयर्थ एकमेवाविकल्पितं यदा विवेकनिपुणा आदौ कृतयुगे युगे यन्मायाफलरूपेण केवलं निर्विकल्पका वाङ्मनोगोचरं सत्यं द्विधा सम्भवद्बृहत् तयोरेकतरोऽयर्थ प्रकृतिसोभयात्मिका ज्ञानं त्वन्यतमो भावः पुरुषसो विधीयते तमोरजः सत्त्वमिति प्रकृतेरपवन्गुणः मया वृक्षोऽभ्यमाणाय पुरुषानुमतेन तेभ्यः सम्भवत्सूत्रं महान् सूत्रेण संयुतः ततो विकुर्वतो जातो यङ्कारो यो विमोहनः वैकारिकस्तेजसश्च तामसश्चेत्यहं ध्रुवा तन्मात्रेन्द्रियमनसां कारणं च तन्मयः अर्थस्तन्मात्रिकाज्ञे तामसादिन्द्रियाणि च तेजसा देवता आसन् एकादश च विकृपात् मया संचोदिताभावः सर्वे संयत्यकारिणः अन्नमत्पादयामासमासुरममायतनमत्तमं तस्मिन्नहं समभवम् अण्डे सलिलसंस्थितो मम नाभ्याम् अभूत्पद्मं विश्वाख्यं चित्र चात्मभूसृजो
सोऽसृजत्तपसा युक्तो रजसा मदनुग्रहात् लोकान् सबालान् विश्वात्मा भूर्भुवस्फुरतित्रधा देवानामुकासीत् स्वर्भूतानां च भुवपदं मर्त्यादीनां च भूर्लोकसिद्धानां तृतीयात् परम् अधोसुराणां नागानां भूमेरोकोऽसृजत् प्रभूतलोक्यां गतयाः सर्वाः कर्मणां त्रिगुणात्मनां योगस्य तमसश्चैव न्यासस्य गतयो मलः महार्जनस्तव सत्यं भक्तियोगस्य मद्गतिः मया कालात्मनाधार्ता कर्मयुक्तमिदं जगद्गुणप्रवाह एतस्मिन् नमज्जन्ति नमज्जति अणो बृहत्कुशस्थल्यो यो यो भावः प्रसिद्ध्यति सर्वोऽप्योभय संयुक्त प्रकृत्याकुर्षेण च यस्तु यस्यादनन्तश्च सवे मध्यं च तस्य विकारो व्यवहारार्थो यथा तेजसपार्थिवः यदुपादाय पूर्वस्तु भावो विकृते परम आदिनन्तो यदा तस्य यत्सत्यमविधीयते प्रगतेर्यस्य पादानाम् आधारः पुरुषपरः सतो विव्यञ्जकः कालो ब्रह्म तत्रत्यं त्वहं सर्गः प्रवर्तते तावत् पौर्वापर्येण नत्यशः महान् गुणवसर्गार्थ सत्यन्तो यावदीक्षणं विरणमया साध्यमानो लोककल्पविकल्पकः पञ्चत्वाय विशेषाय कल्पते भुवने सह अन्ये प्रलीयते मर्त्यम् अन्नं धानासुलीयते ध्याना भूमौ प्रलीयन्ते भूमिर्गन्धे प्रलीयते अप्सो प्रलीयते गंध आपश्य स्वगणे रसे लीयते ज्योतिरसो ज्योतिरूपे प्रलीयते रूपं वायो सचस्पर्शे लीयते चोपिचाम्बरे अम्बरं शब्द तन्मात्र इंद्रियाणि स्वयनसो योनिर्वैकारके सौम्य लीयते मनसीश्वरे शब्दो भूतदमप्येति भूतादिर्महति प्रभो स लीयते महान् स्वेषु गुणेषु गुणवत्तमः त्यव्यक्ते संप्रलीयन्ते तत्काले लीयते व्यये कालो मायामये जीवे जीव आत्मनि मय्यजे आत्मा केवल आत्मस्थो विकल्पायापलक्षणः एवमन्वीक्षमाणस्य कथं वैकल्पिको प्रमा मनसोरति तिष्ठेत व्योम्नि बार्कोदयतमः एष सांख्यपदे प्रोक्त संशयग्रन्थिभेदनः प्रतिलोमानुलोमाभ्यां परापरदृशामया यज श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे चतुर्विंशोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओं नमो भगवते वासुदेवाय अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ पंचविंशोऽध्यायः श्रीभगवानुवाच गुणानां सहस्राणां पुमान् येन यथा भवेत् तन्मे पुरुषवर्येदम् उपधारय संसदः समोदमस्तदीक्षेक्षा तपः सत्यं दया स्मृति तुष्टिस्त्यागो स्पृहा श्रद्धा हृदयादिस्वनिवृता काम इहा मदस्तृष्णा स्तम्भः आशीर्वदा सुखं मदोत्साहो च प्रीतिर्हास्यं वीर्यं बलोद्दमः क्रोधो लोभः नृतं हिंसा याज्या दम्भः क्लमः कलिः शोकमोह विषादार्ति निद्राशाभीरणोद्यमः सत्त्वस्य रजस् चेता स्तमश्चानुपूर्वशः वृत्तयो व्रणितप्राः सन्निपातमथो शृणो सन्निपातस्त्वहमिति ममेत्यध्यभयामति व्यवहार सन्निपातो मनोमात्रेन्द्रियासु धर्मे चार्थे च कामे च यदासु परिनिष्ठता गुणानां सन्निकर्षोऽयं श्रद्धारतिनाभः प्रवृत्तिलक्षणे निष्ठा पुमान् यर्हि गृहाश्रमे स्वधर्मे स्वानुष्ठेन गुणानां संयतर्हि सा पुरुषं सत्त्वसंयुक्तमनुमीयाच्चमादिभिः कामादिभिरजोयुक्तं क्रोधाद्यस्तमसायुतं यजा भजति मां व्यक्ता निरपेक्षस्वकर्मभिः तं सत्त्वप्रकृतिं विद्यात् पुरुषं स्त्रियमेव वा यदा आशसाशास्य मां भजेत् स्वकर्मभिः तं रजः प्रकृतिं विद्यात् विंसामाशस्य तामसं सत्त्वं रजस्तम इति गुणा जीवस्य नैपते त्यक्तजायस्तु भूतानां सज्जमानो निबध्यते यदेतरो जयेत् सत्त्वं भास्वरं विशदं शुभं तदा सुखेन युज्येत धर्मज्ञानादिभिः पुमान् यदा जयेत् तमः सत्त्वं रजः संगं यदाचलं तदा दुःखेन युज्येत कर्मणा यशसा श्रिया यदा जयेत् रजः सत्त्वं तपो मूढं लयं जडं युज्येत शोकमोहाभ्यां निद्रया हिंसयाशया यदा चित्तं प्रसीदेत इन्द्रियाणां च निवृत्ते देहे भयं मनोसंगं तत्सत्त्वं विद्यमत्पदं विकुर्वन् क्रियाचादिरनिवृत्तिश्च चेतसां गात्रा स्वस्थं मनोभ्रान्तं रज एतेर्नशामय सीदच्चित्रं विलीयेत तेत चेतसो ग्रहणे क्षमं मनोनष्टं तमोग्लानिस्तमस्तदुपधारय एदमाने गुणे सत्त्वे देवानां बलमेदते असुराणां च रजसी तमप्युद्यवृक्षसां सत्त्वा जागरणं विद्यात् रजसा स्वप्नमादिशेत् प्रश्वापं तमसा जन्तुस्तुरीयं त्रिषु सन्ततम् उपरि उपरि गच्छन्ति सत्त्वेन ब्रह्मणा जनाः तमसादोदामख्यात् रजसान्तरचारणः सत्त्वे प्रलीना स्वर्यान्ति नरलोकं रजोलया तमोलया स्वरियं यान्ति मामेव निर्गुणा मदर्पणं निष्फलं वा सात्विकं निजकर्मदत् राजसं प्रसङ्कल्पं हिंसा प्रायातितामसं कैवल्यं सात्विकं ज्ञानं रजो वैकल्पिकं चेत् प्राकृतं तामसं ज्ञानं मन्निष्ठं निर्गुणं श्रुतं वनं तु सात्विको वासो ग्रामो राजसोच्यते तामसं ज्योतिसदनं मन्निकेतं तु निर्गुणं सात्विककारको सङ्गी रागान्धो राजसस्मृता तामसस्मृतिविभ्रष्टो निर्गुणो मदपाश्रयः सात्विक्याध्यात्मिके श्रद्धा कर्म श्रद्धा राजसी तामस्य धर्मे या श्रद्धा मत्सेवायां धनुर्गुणा पथ्यं पूतमनायस्तम आहार्यं सात्विकं स्मृतं राजसं चन्द्रियप्रेष्ठं तामसं चार्तिदा शुचि सात्विकं सुखमात्मोत्थं विषयोत्थं तु राजसं तामसं मोहदैन्योत्थं त्रिगुणं मदपाश्रयं द्रव्यं देशं फलं कामो ज्ञानं कर्म च कारकः श्रद्धावस्था कृतनिष्ठा त्रैगुण्य सर्व एव हि सर्वे गुणमया भावः पुरुषाव्यक्ततिष्ठता दृष्टं श्रुतमनध्यातं बध्या वा पुरुषर्षभ एता संस्कृतिः वंशो गुणकर्मनिबन्धना येनेवेन
यदा सौम्य गुणाजीवेन चित्तया भक्तियोगेन मन्निष्ठो मद्भावाय प्रपद्यते तस्मादेहमिमं लब्ध्वा ज्ञानविज्ञानसम्भवं गुणसङ्गं निर्धूय मां भजन्तु विचक्षणाः निस्सङ्गो मां भजेद्विद्वान् अप्रमत्तो जितेन्द्रियः रजस्तमश्चाविजये सत्त्वसंसेवया मुनिः सत्त्वं चाविजयेद्युक्तो नैरपेक्षेण शान्तति सम्पद्यते गुणैर्मुक्तो जीवो जीवं विहाय मां जीवो जीवनिर्मुक्तगुणश्चाशय सम्भ्रमे मयैव ब्रह्मणा पूर्णो न बहिर्नान्तरश्चरेत् श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धपञ्चविंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। षड्विंशोऽध्यायः श्रीभगवानुवाच मल्लक्षणमिमं कायं लब्ध्वा मद्धर्मास्तथा आनन्दं परमात्मानमात्मस्त्वं समपेति मां गुणमय्या जीवयोन्या विमुक्तो ज्ञाननिष्ठया गुणेषु मायामात्रेषु दृश्यमानेषु वस्तुतः वर्तमानोऽपि नपमान् युज्यते वस्तुभिर्गुणैः सङ्गं न कुर्यात् सदा शिष्णोदरतृपां क्वचेत् तस्यानुगतस्तमस्वन्धे पतत्यन्ध्यानुगान्धवात् एल सम्राट् तां गाथा मगायत बृहत्सभा उर्वशीर्विरहान्मह्यन् निर्वण्य शोकसंयमे तत्त्वात्मानं व्रजन्तीं त्वां नग्नोन्मत्तवन् नृप बिलवन्नन्वगाज्वाये घोरे तिष्ठति विक्लभः कामानतृप्तोऽनुजुषन् क्षुल्लका न वर्षयामिनि न वेदयान्तिर्नायान्ति उर्वश्या कष्टचेतनः एलोवाच अहो मे मोहविस्तारः कामकश्मलचेतसा देव्या गृहीत कण्ठस्य नायुकण्डा मे स्मृता नाहं वेदा विनिर्मुक्तः सूर्यो भाव्यतो मया मोषितो वर्षभोगानां वदाहनीगतान्यत अहो मे आत्मसम्मोहो येनात्मायुषतां कृतः क्रीडामेकश्चक्रवर्ती नरदेवशकामणि सपरिच्छदमात्मानं हित्वा तृणमवेश्वरं यान्तिं श्रियं चान्वगमं नग्न अनुमत्तवद्रुधा कृतस्त्वस्यानुभावस्य तेज ईशुत्वमेव योन्वगच्छं श्रियं यान्तिं खरवत्पाडिताडितः को किं विद्या किं तपसा किं त्यागेन श्रुतेन वा किं विविक्तेन मौनेन स्त्रीभिर्यस्य मनोरथं स्वार्थस्याको विदं धिङ्मां मूर्खं पण्डितमानिनं योऽहमीश्वरतां प्राप्य स्त्रीभिर्गोखरवज्जत सेवतो वर्षभोगान् मे उर्वश्या अधरासवं न तृप्यत्यात्मभोकामो बन्युराहृतभिर्यथा पंशल्यापतं चित्तं कोन्नन्यमोचितं प्रभो आत्मरामेश्वरमते भगवन्तमदोक्षजं बोधितस्यापि देव्या मे सूक्तवाक्येन दुर्मते मनोगतो महामोहो नापयात्यजतात्मनः किमेतया नोपकृतं रज्ज्वा वा सर्पचेतसा रज्जस्वरूपावदिशो योह्यं यतजितेन्द्रियः क्वायं बलीमसः कायो दुर्गन्ध्यात्मात्मको शुचिः क्व गुणः सोमनस्याद्य यद्यासो विद्या कृतः पित्रोः किं स्वनुभार्याया स्वामिनोग्रे स्वगृद्धयोः किमात्मनः किं श्रद्धामिति यो नावसीयते तस्मिन् कलिबरे मेध्ये तुच्छनिष्ठे विसज्जते अहो सभद्रं सुनसं सुस्मितं च मुखं श्रिया त्वं मां सुरद्रस्नायु मेदो मज्जास्त्रंहसो बिण्मोत्रपूयरमतां कृमीणां क्रियतन्तरम् अथापीनोपसज्जेत स्त्रीषु स्त्रीणेषु चार्थवेद्विषयेन्द्रियसंयोगान् मनः क्षुभ्यन्ति नान्यथा अदृष्ट्वादश्रुताद्भावान्न भावोपजायते असम्प्रयुञ्जितः प्राणान् साम्यते स्मृतं मनः तस्मात् संगो न कर्तव्यः स्त्रीषु स्त्रीणेषु चेन्द्रिये विदुषां चाप्य विस्रभ्य षड्वर्गः किमुपादृशां श्रीभगवानुवाच एवं प्रकायन् नृपदेवदेवः सौरवशीलोकमथो विहाय आत्मानमात्मन्यवगम्य मां वे उपारमज्ञानविधूतमोह ततो दुःसङ्गमत्सृज्य सस्वसज्जेत बुद्धिमान् सन्त एतस्य चन्द्यन्ति मनोभ्यासङ्गमुक्तिभिः सन्तोऽनपेक्षामच्चत्ता प्रशान्ता समदर्शिना निर्ममानिरहङ्कारा निर्द्वन्द्वा निष्परिग्रहा तेषु नित्यं महाभागेषु मत्कथा सम्भवन्ति तारणां जसतां पुनन्त्यघम् ताये शृण्वन्ति गायन्ति अनुमोदन्ति चामदता मत्पराश्रद्धदादान भक्तिं बन्धति ते मयि भक्तिं लब्धवता साधु किमन्यदवशिष्यते मय्यनन्दगुणे ब्रह्मण्यानन्दानुभवात्मनि यतोपश्रयमाणस्य भगवन्तं भावसं शीतं भयं तमोप्येति साधून् संसेवतस्तदा निमज्जोन्मज्जतां घोरे भवाब्धो परमातान् सन्तो ब्रह्मविदं शान्ता नोदृढेवाप्सुमज्जताम् अन्नं हि प्राणिनां प्राण आर्तानां शरणं त्वहं धर्मो वित्तं नृणां प्रेत्य सन्तोर्वाग्विव्यतोर्णं सन्तो दिशन्ति चक्षुंसि वैरर्का समुत्थिता देवतावान्धवा सन्त आत्माहमेव च वैतसेनस्ततोऽप्येवम् उर्वश्यालोकनिस्पृहा मुक्तसङ्गो महिमेताम् आत्मरामश्च चारः। जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे षड्विंशोऽध्यायः श्रीराधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। ओं नमो भगवते वासुदेवाय। सप्तविंशोऽध्यायः श्रीयुद्धवाच क्रियायोगं समाचक्ष भवदाराधनं प्रभो यस्मात् त्वां ये यथार्चन्ति सात्वता सात्वतर्षभ एतद् वदन्ति मनयो मुहुर्निश्चेयसं नृणाम्
नारदो भगवान् व्यास आचार्योऽङ्गिरसः सदा निःश्रेतं ते मुखाम्भोजात् यदाह भगवान् अजापत्रेभ्यो भृगुमुखेभ्यो दिव्ये च भगवान् भवः एतद्वै सर्ववर्णानाम् आश्रमाणां च सम्मतं श्रेयसामत्तमं मन्ये स्त्रीशूद्राणां च मानद एतत्कमलपत्राक्षं कर्मबन्धविमोचनं भक्ताय चानुरक्ताय ब्रूहि विश्वेश्वरेश्वर श्रीभगवानुवाच नय्यन्तोऽनन्तपारस्य कर्मकाण्डस्य चोद्भवात् संक्षिप्तं वर्णयिष्यामि यथावदनुपूर्वशः वैदिकस्तान्त्रिको मिश्र इति मे त्रिविधोमुखा त्रयाणामीप्सते नैव विधनामां समर्चयेत् यदा स्वनिगमेनोक्तं द्विजत्वं प्राप्य पुरुषः यथा ये चेतमां व्यक्त्या श्रद्धया तन्निबोध मे अर्चायां स्तण्डिलोग्नो वा सूर्यवाप्सुरिद्विजे द्रव्येण भक्तियुक्तोर्चे स्वगुरुं माममाया पूर्वं स्नानं प्रकुर्वीत धौतदन्तोऽङ्गशुद्धये उभयैरपि च स्नानं मन्त्रे मृतग्रहणादिना सन्ध्योपास्त्यादिकर्माणि वेदेन चोदितानि मे पूजां ते कल्प्यते सम्यक् सङ्कल्पः कर्मपावनीं शैलीदारुमयी लोहि लेप्या लेख्या च सकृति मनोमयी मणिमयी प्रतिमाष्टविधा स्मृता चलाचलेति द्विविधा प्रतिष्ठा जीवमन्दिरम् उद्वासावाहनेन स्थिरायामध्वार्चने अस्थिरायां विकल्पस्य स्थण्डलेतो भवेद्वयं स्नपनं विलेप्यायामन्यत्र परिमार्जनं द्रव्ये प्रसिद्धे मद्याग प्रतिमादिश्वमायिनः भक्तस्य च दालब्धे हृदि भावेन चैव हि स्नानालङ्करणं प्रेष्ठमर्चायामेव तद्धवा स्थण्डिले तत्त्वविन्यासो बह्नवाज्यप्रदं हविः सूर्ये चाभ्यरणं प्रेष्ठं सलिले सलिलादिभिः श्रद्धयोपार्थं प्रेष्ठं भक्तेन मम वार्यपि भूर्यप्यभक्तोपरतं न मे दोषाय कल्पते गन्धो धूपसमनसो दीपन्याद्यं च किं पुनः शुचिसंवृतसंभारः प्रादर्भे कल्पितासना आसीनः प्रागुदग्वार्चेत् अर्चायामतसम्मुखः कृतन्यासामदर्चां पाणिना मृजेन् कलशं प्रोक्षणीयं च यथावदुपसाधयेत् तदद्भिर्देवयोजनं द्रव्याण्यात्मानमेव च प्रोक्षपात्राणि त्रीण्यद्भिस्ते द्रव्येषु साधयेत् पाद्य अर्घाचमनीयार्थं त्रीणि पात्राणि देशिकः हृदा शीर्षादशकया गायत्र्या चाभिमन्त्रेत् पिण्डे वायुअग्निसंसद्धि यत्पद्मस्थां परां मम अन्वीं जीवकलां ध्यायेन्नादन्ते शुद्धभावितां तयात्मभूतया पिण्डे व्याप्ते सम्पूज्य तन्मया आवाह्यार्चादिशोभ्यास्थाप्य निस्ताङ्गं मां प्रपूज पाद्योपस्पर्शनादीन पचारान् प्रकल्पये धर्मादिश्च नवभिः कल्पयित्वासनं मम पद्मम् अष्टदलं तत्र कर्णिकाकेसरोर्ज्वहम् अवाभ्यां विदतन्त्राभ्यां मह्यं तु भयसिद्धये सुदर्शनं पाञ्चजन्यं गदाशेषु धनुर्लहान् वसलं कौस्तुभं मालां श्रीवत्सं चानुपूजयेत् नन्दं सुनन्दं गरुडं प्रचण्डं चण्डमेव च महाबलं बलं चैव कुमुदं कुमुदेक्षणं दुर्गां विनायकं व्यासं विश्वक्सेनं गुरून्सुरान् स्वे स्वे स्थान् त्वभिमये मुखान् पूजयेत् प्रोक्षणादिभिः चन्दनो क्षीरकर्पूर कुङ्कुमा गुरुवासदे सलिले श्रापयेन्मर्ते नित्यदार्भवे सति स्वर्णघर्मानुवाकेन महापुरुषविद्या पौरुषेणापि सूक्तेन सामभिराजनादिभिः वस्त्रोपवीताभरणपत्रस्रग्गन्धलेपने अलङ्कुर्वीत सप्रेम मद्भक्तो मां यथोचितं पाद्यम् आचमनीयं च गन्धं सुमनसोक्षतान् धूपदीपयार्याणि अदध्यान् मे श्रद्धयार्चका गुडपायससर्पैंसि शष्कल्यादुपूपमोदकान् संज्ञापदादिसूपाश्च नैवेद्यं सति कल्पयेत् अभ्यङ्गोन्मर्दनादर्शदन्तधावाभिषेचनम् अन्नाद्यगीतनृत्यादि पर्वणि श्रुतान्वहं विधनाभिहिते कुण्डे मेखलागर्तवेदिभिः अग्निमाधाय परितः तमुहेतपाणिनोदितं परिस्तीर्यात् प्रयक्षेदन्वाधाय यथा विधि प्रोक्षण्यासाद्य द्रवाणि प्रोक्षाग्नो भावयेत मां तप्तजाम्बुनदप्लक्ष्यप्रख्यं शङ्खचक्रगदाम्बुजे लसच्चतुर्भुजं शान्तं पद्मकिञ्जल्कभासुतं स्फुरत्किरीटकटककटिसूत्रवराङ्गदं श्रीवत्सवक्षसंभाजत् कौस्तुभं मनमालिनं ध्यायन्यभ्यर्च्य दारुणे हविषा विकृतानि च प्रास्याज्यभागावघारौ दत्त्वा चाज्यप्रतं हविः जुह्यान्मूलमन्त्रेण षोडशर्चावदानतः धर्मादिभ्योऽथान्यायं मन्त्रे सुष्टकृतं बुधः अभ्यर्च्यार्थनमस्कृत्य पादर्शेभ्यो पार्षदेभ्यो बलिं हरेत् मूलमन्त्रं जपेद् ब्रह्म स्मरन् नारायणात्मकं दत्त्वा च मनमुच्छेषं विश्वक्सेनाय कल्पयेत् मुखावासं सुरभिमत्ताम्बूलाद्यमथार्हयेत् उपगायन् गणन्नित्यन् कर्माण्यभिनयन् मम मत्कथाश्रवणयत् शृण्वन् मुहूर्तं क्षणिको भवेत् स्तवेरुच्चावचैस्तोत्रै पौराणे प्राकृतेरपि स्तुत्वा प्रसीद् भगवान्निति वन्दे तदण्डवेत् शिरोमत्पादयो कृत्वा बाहुभ्यां च परस्परं प्रपन्नं पाहि मामेश भीतं मृत्युर्ग्रहाणवात् इति शेषां मया दत्तां शिरस्याधाय सादरम् उद्भासेत् चेदुद्वा
तद्वाष्यं हरिर्ज्योतिष तत्पुनः अर्चादिषु यदा यत्र श्रद्धा मां तत्र चार्चयेत् सर्वभूतेष्वात्मनि च सर्वात्माहमवस्थितः एवं क्रियायोगपथे पमाने वेदतान्त्रिके अर्चन्योभयतः सिद्धिं मत्तो व्यञ्जन्तवीप्सदा मदर्चां सम्प्रतिष्ठाप्य मन्दिरं कारयेत् दृढं पुष्पोद्यानानि रम्याणि पूजा यात्रोत्सवाश्रितान् पूजादीनां प्रवाहार्थं महापर्वस्वथान्वहं क्षेत्रापणप्रग्रामं दत्त्वा मत्साष्टतां यात् प्रतिष्ठया सार्वभौमं सद्मना भुवनत्रयं पूजादीनां ब्रह्मलोकं त्रिभिर्मत्साम्यतायुतां मामेव निरपेक्षेण भक्तियोगेन विन्दति भक्तियोगं सुलभते एवं यः पूजयेत मां यः स्वदत्तां परेर्दत्तां हरेतः सुरविप्रयो मृत्युं स जायते बिड्भुवर्षाणामयुतायुतम् कर्तुश्च सारथेर्हेतुरनुमोदयेतरेव च कर्मणां भागिनः प्रीत्य भूयो भूयसि तत्फलं जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धसप्तविंशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ अष्टाविंशोऽध्याय भगवानुवाच परस्वभावकर्माणि न प्रशंसेन्निगरहेत् विश्वमेकात्मकं पश्यन् प्रकृत्या पुरुषेण च परस्वभावकर्माणि यः प्रशंसन्ति नन्दति स आसु पृश्यते स्वार्थात् असत्याभिनिवेशतः तेजसे निद्रयापन्ने पिण्डस्थो नष्टचेतना मायां प्राप्नोति मृत्युं वा तद्वन्नानार्थदक्पमान् किं भद्रं वा द्वैतस्यावस्तु न क्रियात् वाचोदितं तदनृतं मनसाध्यात्मेव च छायाप्रत्यायाभासा यसन्त्योऽप्यर्थकारिणः एवं देहादयो भावः यच्छन्त्यामृत्युतो भयम् आत्मैव तदं विश्वं सज्जते सजति प्रभुत्राय तेत्रात् विश्वात्मा रियते हरतीश्वरः तस्मान्न्यात्मनोऽन्यस्मादन्यो भावो निरूपितेयं त्रिविधा निर्मूला भातिरात्मनि इदं गुणमयं विद्ये त्रिविधं माया कृतम् एतन् विद्वान् मदितं ज्ञानविज्ञाननैपुणं न निन्दति न च स्तौति लोके चरति सूर्यवत् प्रत्यक्षेणानुमानेन निगमेनात्मसंविदा आद्यन्तवत् सद्व्यात्या निःसङ्गो विचरैदिह श्रीयुद्धोवाच नैवात्मनो न देहस्य संसृतिरिष्टदृश्यो अनात्मस्वदृशोरीश कस्य स्वादुपलभ्यते आत्माभ्यो गुणशुद्धः स्वयं ज्योतिर्नावृत अग्निवद्वारवत् चिद्दिह कस्य संसृति श्रीभगवानुवाच यावद्देहेन्द्रियप्राणैरात्मनः सन्निकर्षणं संसारफलमास्ताव अदपार्थोऽप्यविवेकिनः अर्थीय विद्यमानोऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्ने नर्थागमो यथा प्रतिपद्यश्च प्रश्वापयनर्थबोध स एव प्रतिपद्यश्च नवे मोहाय कल्पते शोकहर्षभयक्रोधलोभमोहस्पृहादय अहङ्कारस्य दृश्यन्ते जन्ममृत्युश्चनात्मनः देहेन्द्रियमनप्राणमनोभिमानो जीवन्तरात्मा गुणकर्ममूर्ति सूत्रं महानित्यरुधुभिगीतः संसार आधापतिकालतन्त्रः अमूलमेतद्बहरूपरूपितं मनोवचः प्राणशरीरकर्म ज्ञानासनोपासनयासने तच्छत्वामनिर्गां विचरत्य तृष्णः ज्ञानं विवेको निगमस्तपश्च प्रत्यक्षमेतुव्यमथानुमानम् आद्यन्तयोरस्य देव केवलं कालश्च हेतुश्च तदेव मध्ये यथा हिरण्यं सुकृतं पुरस्तात् पश्चात् सर्वस्य हिरण्मयश्च तदेव मध्ये व्यवहार्यमाणं नानापदेशे रमश्च तद्वत् विज्ञानमेतत्रेयवस्तमङ्गं गुणत्रयं कारणकार्यकर्तुः समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्त्वं न यद्पुनस्परस्तात् यन्न पश्मान् मध्ये चतन्यव्यपदेशमात्रं भूतं सुसिद्धं न परे च परेण यद् तदेव तत्स्यात् मे मनीषा अविद्यमानोऽप्यभासते यो वैकारिको राजससर्गेश ब्रह्म स्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मविकारजत्रम् एवं स्फुटं ब्रह्मविवेकहेतुभिः परापवादेन प्रसारतेन छत्वात्मसन्देहमुपारमेत स्वानन्दतुष्टो कृवामुखेभ्यः नात्मा बभोः पार्थिवमिन्द्रियाणि देवाय सर्वाय जलं यथा स मनोन्नमात्रं दशना च सत्त्वमहङ्कृतेकं क्षिद्रर्थसाम्यं सम्मायतैकैकरणैर्गुणात्मवे गुणो भवेन्मत्स्वविमुक्तधाम्नः विक्षिप्यमाणैरुतकिं दूषणं घनैरुपेतैर्विगतैरवैकिं यथा नभो वायो नलाम्बुगुणैर्गगा गतागतैर्वर्तगुणैर्न सज्जते तदाक्षरं सत्त्वरजस्तमोमलै रामते संस्कृतिहेतुभिप्रां तथापि संगपरिवर्जनीयो गुणेषु माया रचते सुधावत् मद्भक्ति योगेन दृढेन यावत् रजो निर्षेदमनः कषाय यथा मयो साधु जगत्सतुर्णां पुनः पुनः सन्ततति प्ररोहन् एवं मनोपक्वकषाय कर्म कुयोगिनं विद्यते सर्वसङ्गं कुयोगिनो ये वेदान्तराये मनुष्यभूतैस्त्रिदशोपसृष्टै प्रायते प्राक्तनाभ्यासबलेन यञ्जन्ति योगं न तु कर्मतन्त्रं करोति कर्म क्रियते च तन्तु केनापि शोचोदितानिपातः न तत्र विद्वान् भगतोस्ततोऽपि निवृत्ति तृष्णा सुखानुभूत्या तिष्ठन्तमासीन्न मतप्रजन्तं शयानमक्षन्त वदन्तमन्यं स्वभावमन्यत्कमपीहमानम् आत्मानमात्मस्तमतिर्न वेद यदस्म पश्यत सदेन्द्रियार्थं नानानुमानेन विरुद्धमन्यत् न मन्यते वस्तुतया मनीषी स्वाप्नं यथोत्थाननिरोधानं पूर्वं गृहीतं गुणकर्मचत्रम् अज्ञानमात्मन्यविविक्तमङ्ग निवर्तते तत्पुनरीक्षयैव न गृह्यतेनापि विसृज्यात्मा यथा हि भानो हृदयो नरचक्षुषा तमो निहन्यान्यतो सद्विदत्ते एवं समीक्षा निपुणा सती मे यन्यात्तमिश्रं पुरुषस्य बुद्धे एष
स्वयं ज्योतिरजो प्रमेयो महानुभूति स्वकुलानुभूति एको द्वितीयो वचसां विरामे येने शतावागसवश्चरन्ति एतावानात्मसम्मोहो यद्विकल्पस्तु केवले आत्मन्यते स्वमात्मानम् अवलम्बो न यस्यहि यन्नामगतवर्ग्याहं पञ्चवर्णमवादतं यर्थेनाप्यार्थपादोऽयं द्वयं पण्डितमानिनां योगिनोपक्ययोगस्य यञ्जतः कायोत्थिते उपसर्गे व्यञ्जयेत तत्रायं भेदो विदो योगधारणया काश्चित् आसने धारणान्वितैः तपोमन्त्रोषधे काश्चित् उपसर्गान् विनिर्दहेन् काश्चन ममान ध्यानेन नाम संकीर्तनादिभिः योगेश्वरान् वृत्त्या वा हन्यादशपदात्सनैः केचिदेह मां धीरा सकल्पं वयसि स्थिरं विधाय विविधोपायैरथ युज्यन्ति सिद्धेन हि तत्कुशलाधृत्यं तदा यासो यपार्थक अन्तवत्वा शरीरस्य फलस्यैकवनस्पते योगं निषेवतो नित्यं कायश्चेत्कल्पतां यात् तत्श्रद्धध्यान्यमतयमान् योगमत्सृज्य मत्परः योगचर्यामिमां योगी विचरन् मदपाश्रयः नान्तरायर्विहन्येत निःस्पृहः सुसुखानुभूतिः श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादशस्कन्धे अष्टाविंशोऽध्यायः श्री राधाकृष्णचरणार्पणमस्तु। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरः संकल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम्। अथ एकोनत्रिंशोऽध्यायोवाच सदुश्चरा ममां मन्ये योगचर्यामनात्मनः यथाञ्जसा पपांसद्यत् तन्मे ब्रूह्यञ्जसाच्युत प्रायशः पुण्डरीकाक्ष इञ्जनयोगिनो मनः विषीदन्त्य समाधानं मनो निग्रहकर्षताः अथात आनन्ददुःखं त्वदाम्बुजं हंसाश्रयेरन्नरविन्दलोचन सुखं न विश्वेश्वरयो कर्मभिः स्वन्मायामि भेदानमानिनः किं चित्रमच्युततवेतदशेषबन्धो दासेष्वनन्यशरणेषु यदात्मसात्त्वं यो रोचयः समृगे स्वयमीश्वराणां श्रीमत्किरीटतटपीठपादपीठ त्वं त्वाखिलात्मदैते सुरमाश्रितानां सर्वार्थदं सुकृतविद् विषयेत को वा भजेत् किमपि विस्मृतेन प्रत्यय किं वा भवेन्न तव पादरजोजुषां नः नैवोपयन्ति पचितं कवयश्च वेश ब्रह्मा युषापि कृतमद्वमृदा स्मरन्त स्वन्तर्बहिस्तनवृतामशुभं वितन्वन् आचार्य चैत्यपसा सुगतिं विनक्ति। श्रीशुकवाच एत्योद्धवेनात्यनुरक्तचेतसा पृष्ठो जगत्क्रीडनकस्वशक्तिभिः गृहीतमूर्ते त्रयैश्वरस्वरो जगाद स्वप्रेम मनोहरस्मितः। श्रीभगवानुवाच हन्तते कथयिष्यामि मम धर्मान् सुमङ्गलान् यत्श्रद्धयाचरन्मर्त्यो मृत्युं जयति दुर्जयं कुर्यात् सर्वाणि कर्माणि मदर्थं शनकैः स्मरन् मय्यर्पितं नश्चित्तो मद्धर्मात्ममनोरथिः देशान् पुण्यान् श्रयेत मद्भक्ते साधुविश्रुतां देवासुरमनुष्येषु मद्भक्ताचरितानि च पृथक्सत्रेण वा मह्यं पर्वयात्रा महोत्सवान् कारयद्गीतनित्यात्रेर्महाराज विभूतिभिः मामेव सर्वभूतेषु बहिरन्तर्वावृतम् ईक्षेदात्मनिजात्मानं यथा खममलाशय यदि सर्वाणि भूतानि मद्भावेन महाद्युते सभाजयन मन्यमानो ज्ञानं केवलमाश्रितः ब्राह्मणे पुल्कसेस्तेते स्तेने ब्रह्मणेर्के स्फुलङ्गिके अक्रूरे क्रूरके चैव समदृक्पण्डितो मतः नरेष्वभीक्षणं मद्भावं वंशो भावयतोचरा स्पर्धा सूर्यातिरस्कारा साहङ्काराभियन्तिः विसृज्य जिसमें मानान् स्वान् दृशं ध्रीडां च दैहिकीं प्रणमेदण्डवद्भूमा भूमावाश्चाण्डालगोखरं यावत् सर्वेषु भूतेषु मद्भावो नोपजायते तावदेव उपासीत वाङ्मनः कायवृत्तिभिः सर्वं ब्रह्मात्मकं तस्य विद्यात्ममनीषया परिस्पश्यन् परमेत सर्वतोमुक्तसंशय अयं हि सर्वकल्पानां सदृचीनो मतो मम मद्भावः सर्वभूतेषु मनोवाक्याय वृत्तिभिः न युङ्गोपक्रमे ध्वंसो मद्धर्मस्योद्भवान्नपि मयापि सदा सम्यक् निगृणत्वादनाशः यो यो मयि परे धर्मे कल्प्यते निष्फलाय चेत् तदा यासु नर्थस्यात् भयादेरिव सत्तम एषा बुद्धिमतां बुद्धिर्मनीषा च मनीषिणां यत्सत्यमते मन्त्रतेनेह मर्त्येनाप्नोति मामृतम् एष देवीदः कृष्ण ब्रह्मवादस्य संग्रहः समासव्यासविदना देवानामपि दुर्गमा अवीक्षणशस्त्यकृतं ज्ञानं विस्पष्टयुक्तवत् एतद्विज्ञाय मच्चेत पुरुषो नष्टसंशयः सुविविक्तं तव प्रश्नं मये तद्विधारयेत् सनातनं ब्रह्मगुह्यं परं ब्रह्मादिगच्छति य एतन्मम भक्तेषु सम्प्रदद्यासुपुष्कलं तस्याहं ब्रह्मदायश्च ददाम्यात्मानमात्मना य एतत्समधीयेत पवित्रं परमं शुचि स पूयेताहरहरमां ज्ञानदीपेन दर्शयन् य एतत्श्रद्धयानित्यमव्यग्नः शृणुयान्नरः मयि भक्तिं प्रां कुर्वन् कर्मभिर्न सुबध्यते अप्योध्यवतया ब्रह्म सखे समवधारितम् अभिदेविकहोमोह शोकश्चासौ मनोभवः नेतत्वया दाम्भिकाय नास्तिकाय शठाय च आशुश्रूषोरभक्ताय दुर्विनीताय दीयताम् एतिर्दोषविहीना ब्रह्मण्याय प्रियाय च साधवेषु च ब्रूयात् भक्ति स्याच्छूद्रयोषतां नेतद्विज्ञा जिज्ञासो ज्ञातव्यमवशिष्यते पीत्वा पीयूषमृतं पातव्यं नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे यावानर्थॄणां तात तावान् स्तेहं चतुर्विधा मर्त्यो यदा त्वक्तसमस्तकर्मा निवेदितात्मा विचिकीर्षतो मे तदा मृतत्वं प्रतिपद्यमानो मयात्मभूयाय च कल्पते श्रीशुकुवाच स एव मादर्शति योगमार्गस्तदोत्तमश्लोकवचो निशम्य पद्याञ्जलिप्रीत्युपरद्विकण्ठो न किञ्चिदूचे श्रुपसे प्रताक्ष विष्टभ्य
दत्तं प्रणयावगुणं धैर्येण राजन् बहुमन्यमानः कृताञ्जलिप्रहरयदुप्रवीरं शेषणा स्पृशञ्चरणारविन्दम् उद्धोवाच भद्रापितो मोहमदान्धकारो य आश्रितो मे तपसन्निधानात् विभावसो किं न समीपवगस्य शीतं तमोभिः प्रपन्त्यजाद्य प्रत्यर्पितो मे भवतानुकम्पिना भृत्या विज्ञानमय प्रदीप यत्त्वा कृतज्ञस्तपवादमूलं कोऽन्यत्समीया शरणं त्वदीयं विघ्नश्च मे सुदृढस्नेहपाशो दासारविष्ण्यन्दकसात्वतेषु प्रसार्धसृष्टविविद्धे त्वया स्वमायात्मसुबोधदेहिना नमोस्तुते महायोगिन् प्रपन्नमनुषादिमां यथा त्वच्चरणाम्भोजरति स्यादनपायिनी श्रीभगवानुवाच गच्छोद्भिमयादिष्टो बदरयाख्यममाश्रिमं तत्र मत्पादतीर्थोदेशनानो भस्मर्स्वने सुजे ईक्ष्यालकनन्दाया विधुताशेषकल्मषावसानो बल्कलान्यङ्गवन्यभक्षुकनिस्पृहा यदिक्षुर्द्वन्द्वमात्राणां सुशीलसंगतेन्द्रिया शान्तसमाहितधिया ज्ञानविज्ञानसंयुता मत्तो न शिक्षितं यत्ते विविक्तमनुभावयत् मय्यावेशतवाक्चित्तो मद्धर्मनिरतो भव आते प्रज्जगते तिस्रो मामे शशितः परं श्रीशुकुवाच स एव मुक्तो हरिमेधासोद्भव प्रदक्षिणं तं प्रसज्जपादयो शिरो न ध्यायाश्रुकलाभराद्रति न्यषिञ्चदद्वन्द्वपरोप्यवक्रमे सुदस्तजस्नेहवियोगात्रो न शक्नवस्तं परिहातमातुरा कृच्छं ययो मूर्धनिवर्तपादके बिभन्नमस्कृत्य ययो पुनः पुनः ततस्तमन्तर्यदि सन्निवेश गतो महाभागवतो विशालं यदोपदिष्टां जगदेकवन्दना तपः समास्थाप्य हरिरगात्मनं य एतदानन्दसमुद्रसम्मतं ज्ञानामृतं भागवताभाषितं कृष्णेन योगेश्वरसेविताङ्गणा संश्रद्वयाशेऽपि जगद्विमुच्यते भयमपहन्तं ज्ञानविज्ञानसारं निगमकृतोपजह्वे भृङ्गवद्वेदसारम् अमृतमुदधितश्चापाय यद्वृत्तिवर्ग्या पुरुषमर्षमवाद्यं कृष्णसंज्ञं नतोऽस्मि यज श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् एकादशस्कन्धे एकोनत्रिंशोऽध्यायः श्रीराधा गोविन्दचरणार्पणमस्तु कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः अवतारो हरेर्योऽयं कीर्तयेदन्वहं नरा सङ्कल्पास्तस्य सिद्ध्यन्ति स याति परमां गतिम् ओं नमो भगवते वासुदेवाय त्रिंशोऽध्याय राजोवाच ततो भगवता